ಎಲ್ಲರಿಗೂ ನಮಸ್ಕಾರ ಮೈ ಫುಡ್ ಆ್ಯಂಡ್ ಸ್ಪಿರಿಚುಯಾಲಿಟಿ ಚಾನಲ್ಗೆ ಸ್ವಾಗತ ಸ್ನೇಹಿತರೆ ಓಂ ಶರವಣ ಭವಾಯ ನಮಃ ಸ್ನೇಹಿತರೆ ಎಲ್ಲರಿಗೂ ಕಾರ್ತಿಕ ಮಂಗಳವಾರದ ಶುಭಾಶಯಗಳು ಇವತ್ತು ನಾನು ಸುಬ್ರಹ್ಮಣ್ಯ ಸ್ವಾಮಿಯ ಅಷ್ಟಕ ಕರಾವಲಂಬ ಹಾಕ ಕುಂತೀನಿ ಈ ಅದ್ಭುತವಾದಂತಹ ಸ್ತೋತ್ರವನ್ನು ನೀವು ಹೇಳಿ ಆ ಸುಬ್ರಹ್ಮಣ್ಯ ಸ್ವಾಮಿಯ ಕೃಪೆಗೆ ಪಾತ್ರರಾಗ್ರಿ ಬರೀ ಸ್ತೋತ್ರ ಯಾವ ಥರ ಇದೆ ಅಂತ ನೋಡೋಣ सुब्रह्मण्य अष्टकं करावलम्बस्तोत्र हे स्वामिनाथ करुणाकरदीनबन्धो श्रीपार्वतीशमुखपङ्कजपद्मबन्धो श्रीशादिदेवगणपूजितपादपद्मा वल्लीशनाथ मम देही करावलम्बम् देवादिदेवनुतदेवगणाधिनाथ देवेन्द्रवन्द्यमृदुपङ्कजमञ्जुपाद देवर्षि नारदमुनीन्द्रसुगीतकीर्ते वल्ली सनातमम देहि करावलम्बम् निर्थाकिल रोगहारिन् तस्मात् प्रधान परिपूरितभक्तकामा श्रुत्यागमप्रणववाच्य निजस्वरूपा वल्ली मदेही करावलम्बम् क्रौञ्चासुरेन्द्रपरिखण्डनशक्तिशूल पाशादिशस्त्रपरिमण्डितदिव्यपाणि श्रीकुण्डलीशधृत तुण्डशिकेन्द्रवाह देहि करावलम्बम् देवादिदेवरतमण्डलमध्यद्वेद्य देवेन्द्रपीठनगरम् दृढचापहस्तं शूरं निहत्य सुरकोटिभिरीड्यमाना वल्लीसनातममदेहि करावलम्बम् हाराधिरत्नमणियुक्तकिरीटहारा केयूरमण्डललसत्कवचाभिरामा हे वीरतारक जयामरवृन्दवन्द्या वल्ली सनातममदेहि करावलम्बम् पञ्चाक्षरादिमनुमन्त्रितगाङ्गतो पञ्चामृतै प्रमुदितेन्द्रमुखेर्मुनीन्द्रै पट्टाभिषिक्तहरियुक्तपरा सनाता वल्ली सनातममदेहि करावलम्बम् श्रीकार्तिकेयकरुणामृतपूर्णदृष्ट्या कामाधिरोगकलुषीकृतदुष्टचित्तं भक्त्वा तु मामवकलाधरकान्ति कान्त्या वल्ली करावलम्बम् सुब्रह्मण्यकरावलम्बं पुण्यं ये पठन्ति द्विचोत्तमः ते सर्वे मुक्तिमायान्ति सुब्रह्मण्यप्रसादतः सुब्रह्मण्यकरावलम्बमिदं प्रातरुथायः पठेत् कोटिजन्मकृतं पापं दक्षणादेव नश्यति इति श्रीसुब्रह्मण्यकरावलम्बं समाप्ति श्रीकृष्णार्पणमस्तु थ्याङ्क्स् फार् वाचिङ्ग् स्नेहतरे എല്ലാവർക്കും നമസ്കാരം മറ്റേ ഇന്നൊന്ന് വീഡിയോദി സെഗനി താങ്ക് യു സോ മച്ച്